लोहितो गोपरिगोप्ता वृषभाक्षो वृषप्रियः किनारा शिवः श्रीवत्सवक्षः श्रीपतिः श्रीमताम्बरः श्रीधर श्रीनिवास श्रीनिधि श्रीविभवरः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मदृग्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकवो महाकर्मा महातेजा महोरगः महाकतुर्महायज्ञो महायज्ञो महाहविः सव्यक्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवतीर्थगरो वसुदेता वसुप्रदः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः देवोऽनेकः समर्थक्यं निर्तपदमनुत्तमः लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्द्रनाङ्गली वीरः विषमश्यो धृताशीलधरः भाई साहब थोड़ी दरवाजे लगा दिया है बैठो पहले हाँ बैठो